चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं रामाय रामचन्द्राय रामभद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रये विनाशाय श्रीकृष्णाय वयं नुमः। ॐ श्री सच्चिदानन्दस्वरूपाय वासुदेवाय कृष्णाय नमः। नमो भगवते वासुदेवाय। अद्य अहं सर्वान् नमस्करोमि। पुनः अत्र वयं समुपस्थिताः। मन्येऽहं ध्वनिः अवश्यम् आगच्छति, भवन्तः सर्वेपि शृण्वन्ति। अत्र संस्कृत भारत नामके अन्तर्जाले लाइव समूहे समागतानां सर्वेषां संस्कृतज्ञानां विदुषाम् अहं हृदयेन स्वागतं व्याहरामि। एवञ्च सर्वान् नमस्करोमि। भवन्तः सर्वे विद्वांसः, सर्वेषां स्वागतं हृदयेन अहं करोमीति पुनश्च प्रकृतम् अहम् अनुसरामि, यदर्थं भवतां समक्षम् अहम् आगतोऽस्मि। शेखर ग्रन्थमाश्रित्य किमपि बोधयितुं पाठयितुं शेखरग्रन्थञ्च व्याख्यातुं पुनः अहम् आरभे। तत्र अनभिहिताधिकारविषये काचित् विशिष्टा चर्चा मया उपस्थापिता। भवन्तः सर्वे जानन्त्येव यद् अनभिहिताधिकारविषये भूयसी चर्चा लघुशब्देन्दुशेखरे आहोषित अन्यस्मिन् ग्रन्थे विद्यते। तत्र शेखरमाश्रित्य अनभिहिताधिकारविषये किमपि विशिष्टं तावत् अध्यापनं व्याख्यानम् अहं कर्तुमीहे। तत्र अनभिहिते इत्यस्य अर्थः अस्माभिः पूर्वस्मिन् दिने प्रतिपादितः। अनभिहितः इत्यस्य अर्थः अनुक्तः, अभिहितः इत्यस्य अर्थः उक्तः, अनभिहितः इत्यस्य अर्थः अनुक्तः। एवञ्च कर्मणि द्वितीया इत्यादिषु सूत्रेषु एतस्य सूत्रस्य विनियोगः, तस्य यद्व्यावर्त्यं तत्सर्वं मया प्रतिपादितम्। अनभिहिताधिकारविषये पक्षद्वयं पूर्वस्मिन् दिने मया उपस्थापितम्। एकः पक्षः कारकविभक्त्यर्थः, अपरश्च संख्याविभक्त्यर्थः। कारकविभक्त्यर्थः इत्यस्य अर्थः यदा सूत्रार्थे सूत्रजन्यवाक्यार्थबोधे कर्मणः प्राधान्यं तदा विभक्त्यर्थः कारकमिति इत्येकः पक्षः। यदा सूत्रजन्यवाक्यार्थबोधे विशेषविशेषणभावापन्ने वाक्यार्थबोधे संख्यायाः प्राधान्यं तदा संख्याविभक्त्यर्थः। संख्याविभक्त्यर्थपक्षे सूत्रस्य आवश्यकत्वम्, अनभिहिते इत्याकारकं सूत्रम् आवश्यकं, कारकविभक्त्यर्थपक्षे नावश्यकम्। उक्तार्थानाम् अप्रयोगः इति न्यायेन दोषस्न्यायेन सर्वत्र दूषणस्य वारणात्। अतः कारकविभक्त्यर्थपक्षे सूत्रार्थः कः, संख्याविभक्त्यर्थपक्षे च सूत्रार्थः कः इति विविच्य सर्वं तावत् पृथक्कृत्य
अस्माभिः पक्षद्वयं भवतां पुरतः उपस्थाप्यते। सर्वप्रथमं नागेशभट्टः कारकविभक्त्यर्थपक्षम् उपस्थापयति। एवं नार्थः अनेन सूत्रेण एतस्य सूत्रस्य नोपयोगः अस्मिन् पक्षे इति प्रतिपादयति। एवं भूतं तत्त्वं मया पूर्वस्मिन् दिने तावत् सम्यक्तया वैशद्येन उपस्थापितं। केवलं संस्मरणार्थम् अस्म भवतां सर्वेषां स्मृति आगच्छेत अयं पक्षः, स्मृतौ आगच्छेत अयं पक्षः, तदर्थं पुनः अहं स्मारयामि। शेखरग्रन्थम् अहं पठामि, भवन्तः सर्वे शृण्वन्तु। कारकविभक्त्यर्थः इति पक्षः कथं शेखरकार्येण उपस्थापितः लिखितश्च, शेखरकारस्य नागेशभट्टस्य कथं भूतानि वाक्यानि सन्ति, यत्र कुत्रचित् सन्देहः वाक्यविस्फोरणे तदा अवश्यं मन्येऽहं भवन्तः सर्वे प्रश्नं करिष्यन्ति, लिखिष्यन्ति। तत्र अहं पठामि शेखरग्रन्थं, तदनन्तरम् अग्रे गच्छामि। तत्र यदा कर्मणि इत्यादेः द्वयोकयोः इत्यादयश्च एकवाक्यतायाम् इति शेखरस्य प्रथमं वाक्यं। तत्र इत्यस्य अर्थः पंचकं विभक्त्यर्थः, पंचकं प्रातिपदिकार्थः इति पक्षे यदा कर्मणि द्वितीया इत्यादि सूत्राणां नियमत्वं तस्मिन् काले नियमार्थविचारप्रसङ्गे कर्मणि द्वितीया इति सूत्रस्य द्वयोर्धवचनैकवचने बहुसुबहुवचनम् इत्यादि सूत्रैः साकम् एकवाक्यतया वाक्यार्थबोधो भवति। यदि एकवाक्यतया वाक्यार्थबोधः भवति तदा कः वाक्यार्थबोधः? कर्मणि द्वितीया द्वयोर्धवचनैकवचने इति सूत्रैः साकम् एकवाक्यतया जायमानः बोधः कीदृशः? तदा शेखरकारः लिखति एकस्मिन् कर्मणि इत्यन्वयेन। एकस्मिन् कर्मणि इत्यस्य अर्थः एकत्वविशिष्टे कर्मणि द्वितीयायाः एकवचनं, द्वित्वविशिष्टे कर्मणि द्वितीयायाः द्विवचनं, बहुत्वविशिष्टे कर्मणि द्वितीयायाः बहुवचनम्। एवं भूते सूत्रजन्य वाक्यार्थबोधे बोधे जाते प्राधान्यं कस्य? तदा शेखरकारः लिखति कर्माद्यर्थस्य। एकस्मिन् कर्मणि एकत्वविशिष्टे कर्मणि द्वित्वविशिष्टे कर्मणि बहुत्वविशिष्टे कर्मणि च एवं भूते कर्मणि द्वितीया सूत्रस्य वाक्यार्थबोधे जाते तत्र प्राधान्यं कर्मादि अर्थस्य, कर्माद्यर्थस्य प्राधान्यम्। एकत्वं तावद् विशेषणीभूतं। कर्मणि इत्याकारक सप्तम्यन्तेन उपस्थापितेन पदेन उपस्थापितः यः अर्थः तस्य अर्थस्य प्राधान्यं। तर्हि कर्माद्यर्थस्य यदा प्राधान्यं तदा उक्तार्थानां प्रयोगः इति न्यायेन कार्यसिद्धिः भविष्यति। हरिः सेव्यते इत्यत्र, हरिः सेव्यते इत्यत्र, सेव्यते इत्यत्र यः ते प्रत्ययः सः प्रत्ययः कर्मणि जातः, अतः ते प्रत्ययेन कर्मादिभूतस्य अर्थस्य उक्तत्वात् पुनः तमेव अर्थं बोधयितुं न कश्चन अन्यः प्रत्ययः आगमिष्यति। यतोहि उक्तार्थानां ये अर्थाः उक्ताः तान् अर्थान् प्रतिपादयितुं कश्चन प्रत्ययः नैव आगच्छति इति नियमः। अतः द्वितीयादि विभक्तिः अं प्रत्ययः नागमिष्यति हरिः इत्यत्र तदर्थम् अनभिहिताधिकारः नावश्यकः। यतोहि उक्तार्थानां प्रयोगः न्यायः प्रधान विषये तावत् प्रवर्तते। सूत्रजन्य वाक्यार्थबोधे यस्य प्राधान्यं, यस्य अर्थस्य प्राधान्यं सः अर्थः केनचित् प्रत्ययेन उक्तश्चेत् तदा उक्तार्थानां प्रयोगः अयं न्यायः प्रवर्तते इति एतत् सर्वं प्रतिपादितं नागेशभट्टेन। यदा एकत्वविशिष्टे कर्मणि एवं भूतः वाक्यार्थबोधः तदा नावश्यकः अनभिहिताधिकारः। अतएव शेखरकारो लिखति तदा नार्थो अनेन अधिकारेण, नार्थो अनेन एतस्य अधिकारसूत्रस्य आवश्यकता नास्ति। किन्तु पुनः नागेशभट्टः विचारयितुम् इच्छति यत् कारकविभक्त्यर्थपक्षे अवश्यम् इदं सिद्धं यद् उक्तार्थानां प्रयोगः इति
न्यायेन कार्यं प्रचलिष्यति किन्तु द्वितीया नागमिष्यति इति सिद्धं प्रथमा आगमिष्यति उक्त अभीते कर्मणि प्रातिपदिकार्थे प्रथमा आगमिष्यति एतत् सर्वं सिद्धं किन्तु नागेश भट्टः अग्रे लिखति अस्मिन्नेव पक्षे लिखति कारक विभक्त्यर्थः पक्षे लिखति कारक विभक्त्यर्थ पक्षे एकत्व विशिष्टे कर्मणि अयमर्थः संख्या विभक्त्यर्थ पक्षे कर्मणि यद एकत्वं तत्र द्वितीया इति संख्या विभक्त्यर्थ पक्षे अर्थः संख्या विभक्त्यर्थ पक्षे कर्मणि यद एकत्वं एकत्वस्य प्राधान्यं कारक विभक्त्यर्थ पक्षे एकत्व विशिष्टे कर्मणि अत्र कर्मणः प्राधान्यम् अतः कारक विभक्त्यर्थ पक्षे नार्थः अनेन अनभिताधिकारः नावश्यकः अत्रैव पक्षे अस्मिन्नेव पक्षे नागेश भट्टः अग्रे लिखति यद्यपि दुर्बद्धं सुबद्धम् इति न्यायेन अयं न्यायः दुर्बद्धं सुबद्धं भवति यद्यपि दुर्बद्धं सुबद्धम् इति न्यायेन द्वौ ब्राह्मणौ व्यतिलुनीते इत्यादौ द्योतकवाचकयोः द्योतकयोश्च समुच्चयो दृष्टः इति नागेशस्य इदं वाक्यं व्याख्यानं करोमि तथापि प्रकृते लक्ष्यानुसारात् हरिः सेव्यते कृतः कटः क्रियते कटः इत्यादि लक्ष्यानुसारात् उक्तार्थानाम् इति न्यायानुसरणस्यैव वक्तुं शक्यत्वात् प्रथमं यद्यपि शब्देन शेखरकारः प्रश्नम् उपस्थापयितुम् इच्छति तथापि शब्देन समाधानं दातुम् इच्छति शेखरकारः किं कथयति सत्यम् उक्तार्थानाम प्रयोगः इति सत्यं किन्तु अपरः अपि कश्चन न्यायः यः न्यायः कथयति यद् उक्तेपि अर्थे तम् अर्थं बोधयितुं प्रत्ययः आगच्छति सः न्यायः दुर्बद्धं सुबद्धं भवति दुर्बद्धं यदि हरिः सेव्यते इत्यत्र ते शब्देन यद्यपि हरिनिष्ठं कर्मत्वम् उक्तं तथापि दुर्बद्धं सुबद्धम् इति न्यायेन उक्तेपि कर्मणि द्वितीया आगच्छेत दुर्बद्धं सुबद्धम् इति न्यायेन यदि तत्रापि द्वितीया आगच्छेत तदा अनेन न्यायेन द्वितीया प्राप्ता तदा तद्वारयितुम् अनभिहिताधिकारः आवश्यकः इति प्रश्नं मनसि कृत्य नागेशभट्टः लिखति दुर्बद्धं सुबद्धम् इति न्यायेन दुर्बद्धं सुबद्धम् अयमपि न्यायः प्रवर्तते व्याकरणशास्त्रे दृश्यते सर्वत्र यथा उदाहरणं ददाति द्वौ ब्राह्मणौ इति एकम् उदाहरणं व्यतिलुनीते इति अपरम् उदाहरणं द्वौ ब्राह्मणौ इति एकम् उदाहरणं व्यतिलुनीते इति अपरम् उदाहरणम् एवञ्च हरिः सेव्यते इति उदाहरणम् एवञ्च पक्वस्तण्डुलः इत्युदाहरणम् एतानि उदाहरणानि सन्ति दुर्बद्धं सुबद्धम् इति न्यायस्य द्वौ ब्राह्मणौ अत्र द्वौ इत्यत्र द्विशब्देन द्वित्वस्य प्रतिपादनं जातं द्वौ प्रथमं तावद् उदाहर्तं नागेशभट्टेन द्वौ इति द्वौ इत्यत्र प्रकृतिः द्वि वर्तते प्रत्ययश्च औ इति अतः प्रकृत्या द्विशब्देन प्रकृत्या द्वित्वस्य प्रतिपादनात् पुनः तमेव द्वित्वं प्रतिपादयितुम् औ इति कथमागतः एवं ब्राह्मणौ इत्यत्र ब्राह्मण शब्देन पंचकं प्रातिपदिकार्थः इति पक्षे स्वार्थ द्रव्य लिंग संख्या कारकम् इति पक्षे ब्राह्मण शब्देनैव द्वित्वस्य प्रतिपादनात् तमेव द्वित्वं प्रतिपादयितुं बोधयितुं पुनः औ इति कथमागमिष्यति अतः द्वौ ब्राह्मणौ इत्यत्र दुर्बद्धं सुबद्धं भवति पुनः सा एव विभक्तिः आगता यह अर्थः द्विशब्देन उक्तः तमेव अर्थं बोधयितुम् इदानीम् औ विभक्तिः आगता ब्राह्मणौ इत्यत्रापि ब्राह्मण शब्देन द्वित्वस्य प्रतिपादनात् तमेव द्वित्वं बोधयितुं पुनः औ इति विभक्तिः आगता दुर्बद्धं सुबद्धं भवति इति न्यायेन यदि द्वौ इत्यत्र दुर्बद्धं सुबद्धं भवति इति न्यायेन विभक्तिः उक्तेपि अर्थे आगता तदा हरिः सेव्यते पक्वः तण्डुलः एवञ्च कृतः कटः इत्यादिषु स्थलेषु दुर्बद्धं सुबद्धं भवति इति न्यायेन द्वितीया विभक्तिः कथं न आगच्छति इति प्रश्नः किञ्च
व्यतिलुनीते नागेशभट्टः उदाहरति व्यतिलुनीते व्यतिलुनीते इत्यत्र क्रियायाः विनिमयः तर्हि आत्मने लुनीते इति ते शब्देन क्रियाविनिमयः तावत् प्रतिपादितो भवति एवं व्यतीति उपसर्गेणापि क्रियाविनिमयः तावत् प्रतिपाद्यते तर्हि ते उपसर्गेण व्यतीति उपसर्गेण क्रियाविनिमयस्य प्रतिपादनेपि पुनः क्रियाविनिमयम् उपस्थापयितुं बोधयितुम् आत्मनेपदं कथमागतम् तर्हि व्यतिलुनीते इति दुर्बद्धं सुबद्धं भवति एवंच इत्यादिषु स्थलेषु सर्वत्र प्रकृत्या उपसर्गेण सर्वत्र यः अर्थः प्रतिपादितः तमेव अर्थं बोधयितुं पुनः विभक्ति प्रत्ययश्च आगतः यदि आगतश्चेत् तदा क्रियते कटः हरिः सेव्यते इत्यत्रापि दुर्बद्धं सुबद्धं भवति न्यायेन अत्रापि यद्यपि सेव्यते ते शब्देन ते प्रत्ययेन हरि निष्ठस्य कर्मत्वस्य उक्तेपि पुनः दुर्बद्धं सुबद्धं भवति न्यायेन हरि शब्दात् द्वितीया कथं न भवति इति मनसि तावत् प्रश्नः वर्तते अतएव नागेशभट्टः कथयति यद्यपि दुर्बद्धं सुबद्धं भवति न्यायेन द्वौ ब्राह्मणौ व्यतिलुनीते इत्यादौ द्योतकयोश्च प्रथमं तावत् इदं ध्येयं नागेशभट्टः लिखति द्योतकवाचकयोः आदौ द्योतकवाचकयोः समुच्चयः द्योतकः वाचकश्च पुनः द्योतकयोश्च व्यतिलुनीते इत्यत्र उपसर्ग आत्मनेपदयोः तावत् द्योतकयोः उपसर्गः अपि द्योतकः क्रियाविनिमयस्य ते इत्यपि द्योतकः ते इति आत्मनेपदमपि द्योतकः क्रियाविनिमयस्य तत्र द्योतकयोः समुच्चयः द्वौ इत्यत्र द्विशब्दः वाचकः औ इति द्योतकः ब्राह्मणौ इत्यत्र ब्राह्मणशब्दः द्वित्वस्य वाचकः औ इति विभक्तिः द्वित्वस्य द्योतिका एतावता द्वौ इत्यत्र ब्राह्मणौ इत्यत्र द्योतकवाचकयोः समुच्चयः दृष्टः व्यतिलुनीते इत्यत्र उपसर्गात्मनेपदयोः तावत् द्योतकयोः समुच्चयः उपसर्गः अपि द्योतकः आत्मनेपदमपि द्योतकम् अतः उपसर्ग आत्मनेपदयोः द्योतकयोः चकारेण तत्र हरिः सेव्यते इत्यत्र हरिः सेव्यते द्योतकयोः हरिः सेव्यते इत्यत्र सुपः तिङ् सुपोः हरि सेव्यते इत्यत्र तिङ् वर्तते हरिः इत्यत्र सुप् वर्तते सुप् तिङोः समुच्चयः उभयोरपि द्योतकत्वं सुप् प्रत्ययेनापि द्योतकता आगच्छति एवञ्च तिङ् प्रत्ययेनापि द्योतकता आगच्छति उभयोः द्योतकयोः समुच्चयः अतः हरिः सेव्यतयोः सुप् तिङोः द्योतकयोः दृष्टः एवञ्च द्वौ इत्यत्र द्योतकवाचकयोः समुच्चयः दृष्टः एवञ्च ब्राह्मणौ इत्यत्रापि द्योतकवाचकयोश्च समुच्चयः दृष्टः यदि एवं भूतः तावद् पदार्थः दृश्यते एवं भूतम् अस्थलं तावद् दृश्यते तदा अत्रापि हरिः सेव्यते इत्यत्र द्वितीया कथं द्योतकवाचकयोः अत्रापि समुच्चयः स्यात् हरिशब्देन कर्मत्वम् आगच्छेत हरिः कर्मत्वस्य बोधकः स्यात् तस्यैव कर्मत्वस्य द्योतकः अम्बिभक्तिः आगच्छेत एवञ्च ते इति प्रत्ययेनापि तत्र द्योतकः स्यात् तर्हि अत्रापि तत्र सुप् तिङोः हरिः सेव्यते इत्यत्र यः तिङ् प्रत्ययः सोऽपि द्योतकः हरिः इत्यत्र यदि अम्बिभक्तिः कदाचित् आगच्छेत दुर्बद्धं सुबद्धं भवति न्यायेन यदि हरिः इत्यत्र अम्बिभक्तिः आगच्छेत द्वौ ब्राह्मणौ इतिवत् तदा द्योतकयोः सुप्तिङोः द्योतकयोः अत्रापि समुच्चयः स्यात् यथा व्यतिलुनीते इत्यत्र द्योतकयोः समुच्चयः तथैव हरिः सेव्यते इत्यत्र दुर्बद्धं सुबद्धं भवति न्यायेन कदाचित् हरिशब्दात् अम्बिभक्तिः आगच्छेत तदा सुप्तिङोः द्योतकयोः अत्रापि समुच्चयः स्यात् विभक्तिरपि द्योतिका स्यात्
ते इति विभक्तिरपि द्योतिका स्यात्। अतः उभयोः द्योतकयोः तावत् समुच्चयः अत्रापि स्यात् यद्यपि तस्मात् अनभिहिताधिकारः आवश्यकः दुर्बद्धं सुबद्धं भवति इति न्यायेन पुनः द्वितीया विभक्तिः प्राप्ता कारक विभक्त्यर्थ पक्षेपि इति नागेश भट्टः यद्यपि शब्देन प्रश्नम् उपस्थापयति। पुनश्च अग्रे कथयति यद्यपि दुर्बद्धं सुबद्धं भवति इति न्यायेन द्वौ ब्राह्मणौ व्यतिलुनीते एवं द्योतकयोः वाचकयोः द्योतकवाचकयोः द्योतकयोश्च द्वौ ब्राह्मणौ इत्यत्र द्वौ इत्यत्र द्योतकानुवादयोः ब्राह्मणौ इत्यत्र द्योतकवाचकयोः व्यतिलुनीते इत्यत्र द्योतकयोः यथा समुच्चयः दृष्टः तथा प्रकृते अपि एवं वक्तव्यं किन्तु न भवति। तथापि प्रकृते इत्यत्र हरिः सेव्यते अनभिहिताधिकार विषये अनभिहिताधिकार व्यावर्त विषये लक्ष्यानुसारात् यतोहि यद्यपि द्वौ ब्राह्मणौ इत्यत्र अनुवादिका ब्राह्मणौ इत्यत्र द्योतिका विभक्तिः आगच्छति दुर्बद्धं सुबद्धं भवति इति न्यायेन किन्तु हरिः सेव्यते इत्यत्र दुर्बद्धं सुबद्धं भवति इति न्यायेन द्योतिका विभक्तिः नागमिष्यति। अत्र अयं न्यायः न प्रवर्तते केवलम् उक्तार्थानाम् अप्रयोगः अयमेव न्यायः प्रवर्तते। तत्र नागेश भट्टः कथयति लक्ष्यानुसारात् यदि यत्र दुर्बद्धं सुबद्धं भवति इति न्यायस्य प्रवृत्तिः स्यात् तदा हरिः सेव्यते इत्यत्र स्थाने हरिं सेव्यते इत्याकारक वाक्यप्रयोगः लोके अवश्यं स्यात् किन्तु लोके एतावान् प्रयोगः न दृश्यते। अतः लक्ष्यानुसारात् उक्तार्थानाम् अप्रयोगः इति न्यायानुसरणस्यैव वक्तुं शक्यत्वात् अयमेव न्यायः अस्माभिः अंगीक्रियते। दुर्बद्धं सुबद्धं भवति इति न्यायः हरिः सेव्यते अनभिहिताधिकार विषये नांगीक्रियते लक्ष्यानुसारात् इति नागेश भट्टः कथयति। प्रकृते अभिहित विषये हरिः सेव्यते कृतः कटः पक्वस्तण्डुलः इत्यादिषु सर्वेषु उक्तेषु स्थलेषु लक्ष्यानुसारात् अयं न्यायः न प्रवर्तते। अन्यथा अवश्यम अनुवादिका विभक्ति ही आगच्छेत् द्योतिका च विभक्ति ही आगच्छेत्। अतः लक्ष्यानुसारात् उक्तार्थानाम प्रयोगः इति न्यायानुसरणस्यैव इति एवकारः एवकारद्वारा दुर्बद्धं सुबद्धं भवति न्यायस्य अनुसरणं न क्रियते अपितु लक्ष्यानुसारात् अयमेव न्यायः उक्तार्थानाम् अप्रयोगः इति न्यायानुसरणस्यैव सर्वैः वक्तुं शक्यत्वात्। एवञ्च तत्र लक्ष्यानुसारादिति अयं न्यायः अंगीक्रियते उक्तार्थानाम् अप्रयोगः न्यायः तदा हरिः सेव्यते क्रियते कटः इत्यादिषु स्थलेषु कृतः कटः इत्यादिषु स्थलेषु सर्वत्रापि द्वितीया विभक्तिः न प्राप्ता तत्र द्वितीया विभक्तिः न स्यात्। एतद् व्यावर्तयितुं यद् अनभिहिताधिकारो वर्तते तादृशस्य अनभिहिताधिकारस्य आवश्यकता नार्थः अनेन अनभिहिताधिकारः नावश्यकः कारक विभक्त्यर्थ पक्षे इति नागेश भट्टेन एतत् सर्वं निरूपितम्। एवञ्च कर्मादीनाम् अस्मिन् पक्षे लिखति एवञ्च कर्मादीनां द्योत्यत्वमेव अग्रे लिखति एवञ्च तत्र हरिः सेव्यते इत्यत्र क्रियते कटः इत्यत्र कटं करोति इत्यत्र अनभिहित कर्मणि अभिहिते कर्मणि सर्वत्रापि अनभिहिते कर्मणि यथा कटं करोति हरिं भजति इत्यादिषु सर्वेषु स्थलेषु यदि यादृशं कर्मत्वं तावत् यादृशं कर्म प्रतीतं भवति तत्सर्वं कर्म तावत् द्योत्यतया प्रतीतं भवति विभक्तिस्तावत् तस्य कर्मणः द्योतिका। अतएव लिखति एवञ्च कर्मादीनां द्योत्यत्वमेव कर्मादयः सर्वेपि अर्थार्थाः कर्म करण अधिकरण सर्वेप्यर्थाः द्योत्याः वर्तन्ते। प्रकृतिस्तावत् कर्मादीनां वाचिका विभक्तिस्तावत् कर्मादीनां द्योतिका एतत् सिद्धम्। एवञ्च कर्मादीनां द्योत्यत्वमेव न तावत् वाच्यत्वम् इति नागेश भट्टेन सिद्धान्तितं कारक विभक्त्यर्थ पक्षे। एवञ्च कारक विभक्त्यर्थ पक्षे सूत्रस्य अनभिहिते इति सूत्रस्य आवश्यकता नास्ति सम्यक्तया शेखर कार्येण प्रपञ्चितं। किन्तु पुनः अग्रे लिखति यदा यदा इति पक्षान्तरं तावत् द्योतयति। यदा शब्देन नागेश भट्टः पक्षान्तरं तावत् उपन्यस्यति
पक्षांतरम इत्यस्य अर्थः संख्या विभक्त्यर्थ पक्षः। मया पूर्वमेव उक्तं संख्या विभक्त्यर्थ पक्षे सूत्रार्थः भिन्नः। कर्मणि द्वितीया इति सूत्रे द्वयोर्वचनैकवचने सूत्रस्य अधिकारः गच्छति। यदि द्वयोर्वचनैकवचने इति सूत्रं गच्छति कर्मणि द्वितीया इति सूत्रे तदा सूत्रस्य स्वरूपं भविष्यति। द्वयोकयोः इत्यस्य अन्वयः कर्मणि तदा विशेष विशेषण भावे अत्र व्यत्यासः संख्या विभक्त्यर्थ पक्षे। संख्या विभक्त्यर्थ पक्षे कर्मणि इति तावत् विशेषणीभूतं भवति एवं एकस्मिन् द्वयो इत्यादौ विशेषभूतं भवति। विशेष विशेषण भावे तावत् परिवर्तनं दृश्यते। कारक विभक्त्यर्थ पक्षे एकस्मिन् कर्मणि एवं संख्या विभक्त्यर्थ पक्षे कर्मणि यद् एकत्वं कर्मणि कर्मगतं यत्र द्वित्वं कर्मगतं यत्र बहुत्वं विवक्षितं तत्र द्वितीयायाः एकवचनं द्विवचनं बहुवचनम् एवं सूत्रार्थः सम्पद्यते। संख्या विभक्त्यर्थ पक्षे अतएव नागेश भट्टः लिखति कर्मगते एकत्वे इति अन्वयेन यदा तु कर्मगतम् एकत्वमिति अन्वयेन एकत्व विशिष्टं कर्म इति अन्वयः भिन्नः। कर्मगतं यद् एकत्वं कर्मगतं यद्द्वित्वं कर्मगतं यद्बहुत्वम् एवं भूते सूत्रार्थे विवक्षिते संख्यायाः यदा तत्त्वं संख्यायाः यदा तत्त्वं तत्त्वं नाम प्राधान्यं यदा संख्यायाः प्राधान्यं यतो हि कर्मगते कर्म विशिष्टे एकस्मिन् कर्मत्व विशिष्टे एकत्वे तर्हि कर्मत्वस्य विशेषणत्वम् एकत्वस्य विशेष्यत्वं यदा तत्त्वं संख्यायाः यदा तत्त्वं प्राधान्यं तदा अनभिहिताधिकारितसूत्रम् आरब्धव्यं। यतो हि संख्यायाः प्राधान्ये यतो हि उक्तार्थानाम् अप्रयोगः इति अनेन न्यायेन किं संख्यायाः प्राधान्ये संख्या विभक्त्यर्थ पक्षे क्रियते कटः इत्यादौ दोषः अस्ति न वा इति विचारः प्रथमम् अस्माभिः क्रियते। यथा कारक विभक्त्यर्थ पक्षे उक्तार्थानाम् अप्रयोगः इति न्यायेन दोषः अस्माभिः वादितः तथैव संख्या विभक्त्यर्थ पक्षे क्रियते कटः हरिः सेव्यते इत्यादिषु स्थलेषु दोषवारणं कर्तुं चेत् तदा अत्रापि पक्षे अनभिहिताधिकारस्य नोपयोगः किन्तु दोषवारणं सम्भवति न वा इति विचारः आदौ क्रियते। तर्हि संख्यायाः प्राधान्ये कर्मगते एकत्वे द्वितीया भवति द्वितीयायाः एकवचनं भवति। हरिः सेव्यते इत्यत्र संख्यायाः ते शब्देन तत्र कर्मगत ते प्रत्ययः कर्मणि अपि आगतम् एकत्वेपि संख्यायामपि अयं प्रत्ययः आगतः। अयं प्रत्ययः संख्यामपि बोधयति एकवचनस्य सत्वात् एकत्व विशिष्टे कर्मणि आगतः अयं प्रत्ययः हरिः सेव्यते तत्र ते प्रत्ययः। तर्हि ते शब्देन संख्यायाः अपि प्रतिपादनं ते शब्देन कर्मणः अपि प्रतिपादनं। तर्हि उक्तार्थानाम् अप्रयोगः अन्यायः अत्र प्रवर्तते। यतो हि प्राधान्यं किं वाक्यार्थबोधे कर्मणि द्वितीया सूत्रजन्य वाक्यार्थबोधे कस्य प्राधान्यं कर्मणि द्वितीया एतत् सूत्रजन्य वाक्यार्थबोधे संख्यायाः प्राधान्यम्। अत्र संख्यायाः उक्तत्वं वर्तते उक्तार्थानाम् अप्रयोगः पुनः एव तां संख्यां प्रतिपादयितुम् अं विभक्तिः नागमिष्यति नात्र दोषः। अत्र पक्षे कथम् अनभिहिताधिकारः इति प्रश्नः। यद्यपि अयं प्रश्नः लिखितः नात्र शेखरे अयं प्रश्नः न लिखितः तथापि अहं भवतां समक्षम् एकं प्रश्नम् उपस्थापयामि अग्रे तावत् उत्तरं प्रदास्यामि। भवन्तः सर्वे पश्यन्तु। कर्मगते एकत्वे अत्र एकत्वस्य प्राधान्यं प्रधानीभूते अर्थे उक्तार्थानाम् अप्रयोगः इति न्यायः प्रवर्तते। हरिः सेव्यते इत्यत्र ते प्रत्ययेन संख्यायाः अपि तावत् प्रतिपादनं भवति कर्मणः अपि प्रतिपादनं भवति। यदि संख्यायाः प्राधान्यं तर्हि तामेव संख्यां बोधयितुं पुनः अं विभक्तिः हरिशब्दात् नागमिष्यति उक्तार्थानाम् अप्रयोगः इति न्यायेन। यतो हि उक्तार्थानाम् अप्रयोगः न्यायः प्रधानविषये प्रवर्तते। अप्रधानीभूता कर्मगते एकत्वे इत्यस्मिन् अर्थे प्रधानीभूता संख्या तामेव संख्यां बोधयितुं यदि हरिशब्दात् विभक्तिः अं विभक्तिः प्राप्ता तदा सा विभक्तिः नागमिष्यति उक्त संख्यायाः उक्तत्वात् उक्तार्थानाम् अप्रयोगः न्यायस्य सत्वात्। अतः हरिः सेव्यते क्रियते कटः इत्यादौ संख्या विभक्त्यर्थ पक्षेपि न दोषः कथं तावत् अनभिहिताधिकारः आरब्धव्यः इति नागेशभट्टेन उक्तम् इति प्रश्नः।
तदा भवन्तः इदानीं विचारयन्तु। कृतः कटः इति एकं वाक्यं ददामि, पक्वस्तण्डुलः अपरं वाक्यं ददामि। हरिसेव्यते क्रियते कटः इत्यादौ दोषः नास्ति। इत्यत्र नास्ति दोषः। क्रियते कटः यतो हि संख्यायाः उक्तत्वे अत्र न प्राप्ता भवति अम्बिभक्तिः तामेव संख्यां बोधयितुम् उक्तार्थानाम प्रयोगः इति न्यायात्। किन्तु कृतः कटः इति वाक्यं भवन्तः विलोकयन्तु। कृतः कटः इत्यत्र क्री शब्दात् क्री धातोः अक्ता प्रत्ययः कर्मणि आगतः। यदि क्री धातोः अक्ता प्रत्ययः कर्मणि आगतः न तो संख्यायां, यतो हि कृत प्रत्ययः अक्ता प्रत्ययः संख्यायां न आगच्छति, कर्मणि आगच्छति, कर्तरिव आगच्छति। अत्र कर्मणि प्रत्ययः आगतः कृतः कटः, तर्हि अक्ता प्रत्ययेन किम् उक्तं? क्री धातोः यः अक्ता प्रत्ययः आगतः तेन प्रत्ययेन कट वृत्ति कर्मत्वम् उक्तं। कृतः कटः इत्यत्र कट निष्ठम जत् कर्मत्वं तत् अक्ता प्रत्ययेन उक्तम। किंतु इदानीं सूत्रार्थः कः? कर्मणि द्वितीया सूत्रस्य कर्मगतं जद एकत्वं तत्र द्वितीयायाः एकवचनं। एकत्व संख्यायाः प्राधान्यं, संख्या विभक्त्यर्थ पक्षः। जेन प्रत्ययेन संख्या उक्ता भविष्यति तत्रैव उक्तार्थानां प्रयोगः न्यायः प्रवृत्तो भविष्यति। कृतः कटः इत्यत्र अक्ता प्रत्ययेन संख्यायाः उक्तत्वं नास्ति, अपितु कट वृत्ति कर्मत्वस्य उक्तत्वम्। अतः संख्यायाः अनुक्ते संख्या अनुक्ता वर्तते। अतः यदि संख्या अनुक्ता या प्रधानीभूता संख्या सा उक्ता नास्ति अक्ता प्रत्ययेन, अतः अयं न्यायः अत्र प्रवृत्तो न भवति। एतस्य न्यायस्य प्रवृत्तेरभावात् कर्मणि द्वितीया इति सूत्रेण इदानीं तत्र अनुक्तां संख्यां बोधयितुं कृतः कटः इत्यत्र संख्या केनापि प्रत्ययेन न उक्ता। अतः अनुक्तां संख्यां प्रतिपादयितुं पुनः अं विभक्तिः कट शब्दात् आगमिष्यति। सा च विभक्तिः आगमिष्यति, सा च विभक्तिः न स्यात्, अं विभक्तिः नागच्छेत्। तदर्थम् अनभिहिताधिकारः आवश्यकः इति शेखरस्य अभिप्रायः। शेखरकारः लिखति कर्मगते एकत्वे इत्यन्वयेन संख्यायाः तत्त्वं प्राधान्यं यदा तदा सूत्रम् आरब्धव्यम्। यतो हि उक्तार्थानां प्रयोगः न्यायः प्रधानीभूते अर्थे प्रवर्तते। कृतः कटः इत्यत्र प्रधानीभूतः अर्थः कर्मपदार्थः नास्ति। कर्मणि कर्मगतं यद् एकत्वम् एवं भूते वाक्यार्थे अत्र कर्म अप्रधानीभूतम्। अतः अप्रधानीभूते पदार्थे अप्रधानीभूतस्य अर्थस्य उक्ते उक्तार्थानाम् अयं न्यायः न प्रवर्तते। न्यायस्य अप्रवृत्त्या कृतः कटः इत्यादौ अनभिहिताधिकाराभावे तत्र द्वितीया प्राप्ता, तां द्वितीयां वारयितुम् अनभिहिताधिकारः आवश्यकः इति शेखराभिप्रायः। मन्येऽहं भवन्तः सर्वे अवश्यमेव अवगमिष्यन्ति अवगच्छन्ति च। अतएव नागेशभट्टः लिखति यदा तु कर्मगते एकत्वे इत्यनेन संख्यायास्तत्त्वं प्राधान्यं तदा सूत्रम् आरब्धव्यं। कृतः कटः इत्यत्र अक्ता प्रत्ययेन कटवृत्ति कर्मत्वं यदुक्तं तद् अप्रधानीभूतम्। अप्रधानीभूते पदार्थे उक्ते उक्तार्थानां न्यायः न प्रवर्तते। न्यायस्य अप्रवृत्त्या कट शब्दात् अनभिहिताधिकाराभावे कर्मणि द्वितीया सूत्रेण द्वितीया प्राप्ता, तां द्वितीयां वारयितुम् अवश्यम अनभिहिति सूत्रम आरब्धव्यम। आरब्धे सूत्रे अनभिहिते कर्मणि द्वितीया भवति। कृतः कटः इत्यत्र कटवृत्ति कर्म अभिहितं कर्म वर्तते, न अनभिहितं कर्म, अतः द्वितीया न भविष्यति इति अनभिहिताधिकारस्य संख्या विभक्त्यर्थ पक्षे प्रयोजनम्। मन्येऽहं भवन्तः सर्वे ज्ञातवन्तः, भवन्तः सर्वे सर्वैः भवद्भिः ज्ञातम्। अग्रे अहं कथयामि। संख्या विभक्त्यर्थ पक्षः इति अयं पक्षः आगतः, सूत्रम् आवश्यकं। कारक विभक्त्यर्थ पक्षः सूत्रं नावश्यकम्। एकस्मिन् कर्मणि एवं भूते अर्थे कृतः कटः इत्यत्र न दोषः। प्रधानीभूतः यः अर्थः कर्मत्व भूतः अर्थः सः अर्थः उक्तः,
उक्तार्थानाम अप्रयोग है न्यायेनैव कार्यं भविष्यति लक्ष्यानुसारात् दुर्बद्धं सुबद्धं भवति न्यायः न प्रवर्तते केवलम् अयमेव न्यायः प्रवर्तते एतत् सर्वं विचारितम् अग्रे तावत् पुनः नागेशभट्टः कथयति यदि विभक्ति यदि कर्म इति द्योत्यं वर्तते हरिं भजति कटं करोति इत्यादिषु ओदनं पचति इत्यादिषु वाक्येषु कट शब्देन प्रतिपाद्यं कट शब्देन वाच्यं यत् कर्म हरिं भजति इत्यत्र हरि शब्देन उपस्थापितं यत् कर्म यदि सर्वविधं कर्म तत्तत् प्रकृत्या उपस्थापितं यत् कर्म प्रकृतिवाच्यं प्रत्ययवाच्यं नास्ति तदा इदं कर्म विभक्त्यर्थः विभक्तिवाच्यम् इति व्यवहारः कथं संगच्छते इति शेखरकारस्य पुनः अयं प्रश्नः यतो हि विभक्त्यर्थत्व व्यवहारः भवति कर्मादिषु पदार्थेषु कर्मादिषु अर्थेषु विभक्त्यर्थत्व व्यवहारः विभक्त्यर्थः तर्हि करणादि पदार्थः विभक्त्यर्थः कर्मादि पदार्थः विभक्त्यर्थः इति व्यवहारः कथं भविष्यति यतो हि नायं विभक्त्यर्थः अपि तु प्रकृत्यर्थः यदि प्रकृत्यर्थः तर्हि विभक्त्यर्थत्व व्यवहारः कथम् एतेषु भविष्यति इति प्रश्नः एतादृशं प्रश्नं मनसि कृत्य उत्तरयति भाष्ये एषु इत्यस्य अर्थः कर्माद्यर्थेषु अहं शेखरं तावत् पठामि भाष्ये एषु इत्यस्य अर्थः कर्माद्यर्थेषु कर्म करण अधिकरणादि अर्थेषु विभक्त्यर्थत्व व्यवहारः कथं द्योत्यतयैव यतो हि एते सर्वेपि कर्माद्यर्थाः विभक्ति द्योत्याः अतएव द्योतकपक्षमाश्रित्य एतेषु विभक्त्यर्थत्व व्यवहारः यतो हि एते सर्वेपि अर्थाः विभक्तिवाच्याः न सन्ति अतः एतेषु विभक्त्यर्थत्व व्यवहारः न भविष्यति कथं भाष्ये विभक्त्यर्थत्व व्यवहारः कृतः इति प्रश्नः तादृशं प्रश्नं मनसि कृत्य नागेशभट्टः लिखति भाष्ये एतेषु अर्थेषु यः विभक्त्यर्थत्व व्यवहारः कृतः भाष्ये तत्सर्वोऽपि व्यवहारः द्योत्यताम् आदाय यतो हि एते सर्वेपि विभक्ति द्योत्याः अतएव विभक्त्यर्थाः इति व्यवहारः भाष्यकारेण कृतः मन्ये हम भवद्भिः ज्ञातम् एवं भाष्या विभक्त्यर्थत्व व्यवहारः द्योत्यतयैव न तु एतावता भ्रमितव्यं न तु एतावता तच्छक्यत्वम् एतेषां भ्रमितव्यम् अतएव न एतावता यतो हि विभक्त्यर्थत्वम् एतेषु व्यवहारः इति पक्षमा विभक्त्यर्थत्व व्यवहार भाष्यकारेण कृतः इति व्यवहारेण न तावत् एतेषां कर्मादि पदार्थानां विभक्ति शक्यत्वम् इति भ्रमितव्यम् एतावान् एतादृशः भ्रमः न कर्तव्यः यद् एते अर्थाः विभक्तिशक्याः विभक्तिवाच्याः तर्हि एते सर्वेपि अर्थाः विभक्तिशक्याः एतावान् भ्रमः न कर्तव्यः अतएव नागेशभट्टः लिखति न एतावता एतेषां तच्छक्यत्वं विभक्तिवाच्यत्वम् इति भ्रमितव्यम् अन्यथा नियमत्वानुपपत्तिः यदि प्रकृतिवाच्यत्वम् एतेषां न स्यात् तदा कर्मणि सूत्रं व्यर्थमेव न स्यात् यतो हि पंचकं प्रातिपदिकार्थपक्षे विभक्ति कर्माद्यर्थाः प्रकृतिवाच्याः सिद्धाः पुनः तमेव अर्थं बोधयितुं विभक्तिः किमर्थम् एतत् सर्वं व्यर्थीभूय तावत् सूत्राणां नियमत्वं यदि विभक्तिवाच्यत्वम् एतेषां स्यात् तदा नियमत्वानुपपत्तिः स्यात् अतः एवं न भ्रमितव्यं यद् एते सर्वेपि अर्थाः विभक्तिवाच्याः अपि तु विभक्तिद्योत्याः इति द्योतकपक्षमाश्रित्यैव भाष्ये एतेषां विभक्त्यर्थत्वव्यवहारो कृतः अतः विभक्त्यर्थत्वव्यवहारे द्योतकपक्षेपि विभक्त्यर्थत्वव्यवहारे न काचित् क्षतिः नायं भाष्यविरोधः इति नागेशभट्टस्य आशयः भाष्यविरोधो नास्ति यतो हि केषाञ्चित् विदुषां मनसि अयं प्रश्नः अस्ति यदि विभक्तिवाच्याः न सन्ति कथं विभक्त्यर्थत्वव्यवहारः तदा तस्य प्रश्नस्य तस्याः शङ्कायाः इदमेव समाधानं यद् द्योत्यत्वम् आश्रित्य द्योतकपक्षम् आश्रित्य यतः
एते विभक्ति द्योत्याः अतएव एतेषां विभक्त्यर्थत्व व्यवहारः अतः न भाष्यस्य भाष्यासंगतिः एतत् सर्वं नागेशभट्टेन तत्र अस्पष्टं बहुषु बहुवचनेति सूत्रे तावत् भाष्ये एवं तत्तद् ग्रन्थेषु एतत् सर्वं निरूपितम् अतः द्योतकत्वपक्षेपि विभक्त्यर्थत्व व्यवहारे क्षतिर्नास्ति। किन्तु पुनः तावत् एकः प्रश्नः इदानीम् आगच्छति। हरिः सेव्यते इत्यत्र कारक विभक्त्यर्थ पक्षे अनभिहिताधिकार सूत्रम नावश्यकम मया प्रतिपादितम। एकस्मिन् कर्मणि एवं भूते अर्थे कर्मणि द्वितीया सूत्रस्य कृते प्रधानीभूतः यः कर्मत्वभूतः अर्थः सः अर्थः हरिः सेव्यते इत्यत्र प्रत्ययेन उक्तः। प्रधानीभूते अर्थे उक्ते उक्तार्थानाम् अयं न्यायः प्रवर्तते। अतः उक्तम अर्थम बोधयितुं पुनः द्वितीया न प्राप्ता तदर्थम अनभिहिताधिकारः न आवश्यकः इति एतत् सर्वं प्रतिपादितम्। अत्र पुनः प्रश्नम् अस्मिन् विषये इदानीम् उपस्थापयति। सः कथयति यतो हि केषाञ्चित् प्रश्नः उक्तार्थानाम् अप्रयोगः अन्यायः द्योतक विषये न प्रवर्तते इति केषाञ्चित् प्रश्नः। यदि द्योतक विषये उक्तार्थानाम प्रयोगः न्यायः न प्रवर्तते तदा हरिः सेव्यते इत्यत्र न्यायः तावत् प्रवृत्तो न भविष्यति। क्रियते कटः इत्यत्र उक्तार्थानाम अप्रयोगः एतस्य न्यायस्य संचारो न भविष्यति चेत् तदा द्वितीया प्राप्ता। अतः कारक विभक्त्यर्थ पक्षेपि द्वितीया विभक्तिं वारयितुम् अनभिहिताधिकारः आवश्यकः। यतो हि उक्तार्थानाम् अप्रयोगः वाचक विषये प्रवर्तते द्योतक विषये न प्रवर्तते इति केषाञ्चित् प्रश्नः। तादृशं प्रश्नम् इदानीं मनसि कृत्य नागेशभट्टः लिखति यद् द्योतक विषयेपि उक्तार्थानामिति न्यायः अधिपरि अनर्थकौ इति सूत्रे भाष्ये दृश्यते। यतो हि इदम् उत्तरमस्ति। मनसि प्रश्नः कः? द्योतक विषये अयं न्यायः न प्रवर्तते, वाचक विषये प्रवर्तते। यदि वाचक विषये प्रवर्तते तदा विभक्तिस्तावत् द्योतिका, अत्र न्यायः तावत् न प्रवृत्तो भविष्यति, अनभिहिताधिकारः आवश्यकः। एतस्मिन् विषये लिखति नागेशभट्टः यद् द्योतक विषयेपि उक्तार्थानामिति न्यायः अधिपरि अनर्थकौ इति सूत्रे भाष्ये दृश्यते। अर्थात् एतस्य इदं तात्पर्यं यद् द्योतक विषयेपि उक्तार्थानाम प्रयोगः अयं न्यायः प्रवर्तते। कुत्र आगतं? यद् द्योतक विषये अयं न्यायः प्रवर्तते तदा नागेशभट्टः सन्दर्भं ददाति अधिपरि अनर्थकौ इति सूत्रे द्योतक विषयेपि अयं न्यायः तावत् प्रवृत्तो जातः भाष्यकारेण न्यायस्य संचारः भाष्यकारेण कृतः अधिपरि अनर्थकौ इति सूत्रे भाष्ये। तत्र भाष्यं कीदृशं तद्भाष्यम् इदानीं नागेशभट्टः उपस्थापयति। तत्र हि तदेव भाष्यमहं पठामि। भवद्भिः ज्ञातं द्योतक विषये अयं न्यायः प्रवर्तते। कुत्र आगतम्? अधिपरि अनर्थकौ इति सूत्रे भाष्ये। तत्रत्यं भाष्यं किं? स्वयमेव नागेशभट्टः तत्रत्यं भाष्यम् इदानीं लिखति। इदानीं भाष्यं तावद् उपन्यस्यति, उपस्थापयति तद्भाष्यं। तत्र हि इत्यस्य अन्वयः कृतम् इत्यनेन साकं वर्तते। अग्रे ग्रन्थे कृतम् इति पदम् आगमिष्यति। तत्र हि कृतं किं कृतं मध्ये तावत् सर्वं निरूपितम्। अहं पठामि, द्रष्टव्यम्। भाष्यकारः अधिपरि अनर्थकौ इति सूत्रे कथयति। अधिपरि अनर्थकौ अधिपरि कर्म प्रवचनीय संज्ञकौ भवतः सूत्रार्थः। अधिपरि अनर्थकौ, अधि अपि अनर्थकः, परि इति उपसर्गः अनर्थकः, अधि इत्यपि अनर्थकः। अनर्थकः अधिः कर्म प्रवचनीय संज्ञकः, अनर्थकश्च परि कर्म प्रवचनीय संज्ञकः। यदि अधिपरि अनर्थकौ तदा भाष्यकारः लिखति कथम् अधिपरि इत्यस्य अनर्थकत्वम्। अधि इति अनर्थकः कथम्, परि इति अनर्थकः कथम्, कुतो अध्यागच्छति, कुतो पर्यागच्छति, एतानि उदाहरणानि अधिपरि अनर्थकौ इति सूत्रे आगतानि सन्ति। कुतो अध्यागच्छति इत्यत्र भाष्यकारः लिखति। इदानीं तं ग्रन्थम् अहं पठामि। तत्र हि भाष्ये अध्यागच्छति इत्यादौ आगच्छति इत्यतः अध्यागच्छति, अधि आगच्छति, तर्हि अध्यागच्छति इत्यादौ आगच्छति इत्यतः
अनधिकार्थयोः अधिपर्योः अध्यागच्छति पर्यागच्छति इत्यत्र आगच्छति इत्यतः अनधिकार्थयोः अधिपर्यो अनधिकार्थयो अधिकः कश्चन अर्थः नास्ति। आगच्छति इत्यस्य यो हि अर्थः स एव अर्थः अधि इत्यस्य परि इत्यस्य। अतः अध्यागच्छति पर्यागच्छति इत्यादौ आगच्छति इत्यतः अनधिकार्थयोः अधिपर्योः न अधिकः अर्थः वर्तते अधि इत्यस्य न वा अधिकः अर्थः परि इत्यस्य। अतः अनधिकार्थयोः अधिपर्ययोः प्रयोगस्य इदानीं प्रयोगस्य उक्तार्थानामिति न्यायेन अभावम् आशंक्य उक्तार्थानाम प्रयोगः इति न्यायस्य संचारः भगवता भाष्यकारेण कृतः। अधिपरि इत्यत्र आगच्छति इत्यनेन यावान् अर्थः प्रतिपाद्यते तदेव अर्थः अधि इत्यस्य। आगच्छति इत्येतद् अर्थातिरिक्तः कश्चन अन्यः अर्थः ततोप्यधिकः अर्थः अधि इत्यस्य परि इत्यस्य नास्ति। यदि स एव अर्थः तदा सः अर्थः आगच्छति इत्यनेन उक्तः। यदि आगच्छति इत्यनेन यो हि अर्थः उक्तः तमेव अर्थं प्रतिपादयितुं पुनः अधि इति न आगमिष्यति परि इति नागमिष्यति। अतः कर्म प्रवचनीयादि संज्ञा कथं भविष्यति तस्य प्रयोगः कथं भविष्यति उक्तार्थानाम प्रयोगः इति न्यायेन। भवद्भिः ज्ञातम् आगच्छति शब्देन यः अर्थः प्रतिपाद्यते सः अर्थः अधिशब्देनापि प्रतिपाद्यते न ततोप्यधिकः कश्चिदर्थः प्रतिपाद्यते। यः अर्थः प्रतिपाद्यते आगच्छति तदा आगच्छत् शब्देन यः सः अर्थः उक्तः तमेव उक्तम् अर्थं प्रतिपादयितुम् अधि इत्यस्य परि इत्यस्य प्रयोगः न प्राप्तः उक्तार्थानाम प्रयोगः इति न्यायेन आशंक्य अधि परि इति प्रयोगस्य अभावम् आशंक्य अधि परि इति प्रयोगः न प्राप्तः उक्तार्थानाम प्रयोगः इति न्यायेन। तत्र अधिः द्योतकः परि इति द्योतकः आगच्छति इत्यत्र वाचकः। तर्हि आगच्छति शब्देन यः अर्थः आगच्छति सः वाच्यते सः अर्थः वाच्यः। तर्हि द्योतक विषयेपि न्यायस्य प्रवृत्तिः न्यायस्य संचारः भाष्यकारेण कृतः। यदि द्योतक विषये न्यायः न प्रवर्तते तदा कथं भाष्यकारः एवं कुर्यात् उक्तार्थानाम प्रयोगः इति न्यायेन अधि इत्यस्य प्रयोगः न प्राप्तः परि इत्यस्य प्रयोगः न प्राप्तः इति एतादृशीं शङ्कां कथं भाष्यकारः कुर्यात् इति भाष्यस्य असङ्गतिः स्यात्। अतः उक्तार्थानाम प्रयोगः न्यायः द्योतक विषयेपि प्रवर्तते इति भाष्यादागच्छति। अतएव अग्रे लिखति अध्यागच्छति इत्यतः पर्यागच्छति इत्यतः आगच्छति इत्यतः अधि इत्यस्य प्रयोगः इदानीम् उक्तार्थानाम प्रयोगः इति न्यायेन प्रयोगस्य अभावम् आशंक्य पुनः समाधानं करोति भाष्यकारः। तत्र समाधिं तावद् इदानीं ददाति भाष्यकारः। अपूपौ द्वौ इत्यादौ अपूपौ द्वौ इत्यत्र अपूपौ द्वौ इत्यत्र यथा अपूप शब्देन द्वित्वस्य प्रतिपादनेपि अविभक्तिः आगच्छति द्वौ शब्देन द्विशब्देनापि यथा द्वित्वस्य प्रतिपादनादपि अविभक्तिः आगच्छति उक्तार्थानाम् अप्रयोगः न्यायस्य जागरूकत्वेपि अपूपौ इत्यत्र अपूप शब्देन द्वित्वस्य प्रतिपादनेपि उक्तेपि औ आगच्छति द्वौ इत्यत्र द्विशब्देन द्वित्वस्य उक्तेपि तमेव उक्तम् अर्थं प्रतिपादयितुम् अविभक्तिः आगच्छति यथा अपूपौ द्वौ इत्यादौ उक्तार्थानां प्रयोगदर्शनेन उक्तेपि अर्थे प्रयोगः दृश्यते इति समाधानं कृतं भाष्यकारेण। यदि द्योतक विषये अयं न्यायः न प्रवृत्तः स्यात् तदा अधिपरि अनर्थकौ सूत्रे आगच्छति इत्यतः अनधिकस्य अर्थस्य अदर्शनात् उक्तार्थानाम प्रयोगः इति न्यायेन अधिपरि इति प्रयोगस्य प्रयोगस्य अभावः प्राप्तः एतादृशी शंका भाष्यकारेण या कृता सा शंका सर्वथा निर्मूला स्यात्। शंकायाः तावत् अवसरः न स्यात्, शंकायाः उच्छेदापत्तिः भाष्ये स्यात्।
अतः भाष्यस्य असंगत्यापत्तिः अतः तदेव भाष्यम तद्भाष्य प्रामाण्यात् कल्पते यद उक्तार्थानाम अप्रयोगः न्यायः द्योतक विषयेपि प्रवर्तते इति निश्चितो जातः। अतः हरिसेव्यते इति द्योतक विषयेपि अयं न्यायः प्रवृत्तो भविष्यति। एवञ्च न्यायेनैव सिद्धे अनभिहिताधिकारः नावश्यकः यद् भाष्ये शेखरे च उक्तं तत्सर्वं सत्यमागतम्। अग्रे कथयति तत्र हि अपूपौ द्वौ इत्यत्र हि द्विशब्द अपूप शब्दयोः वाचकयोः द्विशब्दः द्वित्वस्य वाचकः अपूप शब्दः द्वित्वस्य वाचकः तर्हि वाचकयोः प्रकृति प्रत्ययोः वाचक द्योतकयोः अपूपौ इत्यत्र प्रकृति प्रत्ययोः अपूपौ इत्यत्र अपूप प्रकृतिः वाचिका वर्तते औ इति विभक्तिर्द्योतिका वर्तते। अतः वाचक द्योतकयोः द्वौ इत्यत्र द्वौ इत्यत्र अनुवादकयोश्च तयोः वाचकानुवादकयोश्च द्वत्वस्य अनुवादिका विभक्तिः औ विभक्तिः। अतः द्वौ इत्यत्र वाचकानुवादकयोः अपूपौ इत्यत्र प्रकृति प्रत्ययोर्वाचक द्योतकयोः द्वौ इत्यत्र तयोः वाचक अनुवादकयोश्च यथा समुच्चयः दृश्यते तथैव अध्यागच्छति पर्यागच्छति इत्यत्रापि उक्तेपि अर्थे तत्र अधीत्यस्य प्रयोगः भविष्यति येन कर्म प्रवचनीय संज्ञा भवति कुतो अध्यागच्छति प्रयोगः सिद्ध्यति। अतः इदं निश्चितं जातं यद् अवश्यमेव उक्तार्थानां प्रयोगः न्यायः द्योतक विषये प्रवर्तते। अतः हरिसेव्यते इत्यत्र द्योतक विषये अत्र न्यायस्य प्रवृत्तिः जाता। अतः उक्तार्थानां प्रयोगः इति न्यायेन कृतः कटः हरिसेव्यते क्रियते कटः इत्यादि सर्वेष्वप्य स्थलेषु अनेनैव न्यायेन विभक्तिः वारिता भविष्यति। विभक्तिवारणाय द्वितीया विभक्तिवारणाय अनिभीते इत्याकारकं सूत्रं नावश्यकं यत् कारक विभक्त्यर्थपक्षे शेखरकारेण प्रतिपादितं तत्तु सत्यम्। एतदेव अत्र उक्त्वा अहम् अत्रैव विरमामि। सर्वान् नमस्करोमि। धन्यवादाः नमस्काराः। पुनः अन्यस्मिन् दिने पुनः द्वितीये दिने अग्रे द्योतक विषये न्यायः प्रवर्तते नेवा बहूनि प्रमाणानि सन्ति। जानि जानि प्रमाणानि द्योतक विषये अयं न्यायः प्रवर्तते जानि जानि प्रमाणानि शेखर कार्येण दत्तानि तेषां सर्वेषां प्रमाणानां तावद् व्याख्यानम् अहं करिष्यामि। अत्रैव अहं विरमामि। धन्यवादाः नमस्काराः।